आचरितं तव धर्मः, आचरितं त्वया धर्मः। तो काक्वा यदि उच्यते तर्हि एवम् अस्य अर्थः भवति यत् त्वया धर्मः न आचरितम्। ये संस्कृते लट् लकारे प्रयोगः वर्तते। तो तत्र काक्वा प्राप्यं सर्वं न लभ्यते, तद अप्रमेयम् अतुलं प्राप्य सर्वं न लभ्यते, अर्थात किं किं न लभ्यते। तो श्रीचरणः काव्य काक्वा सर्वं न लभ्यते अपि तु लभ्यते। सर्व सर्वात्मा अमृतेश भैरवता विद्यत इत्यर्थः। एकेन तथा जी काव्य प्रकाशे वर्तते न काक्वा काव्य प्रकाशे भी वर्तते। काको व्यंगः काको व्यंगः वक्रोक्ति इत्यस्य उपजीव्यौ। तो काक्वा यद वक्तव्यम आचरितं धर्मः त्वया अर्थात न आचरितम्। एवं तत्र सर्वं न लभ्यते अर्थात किं किं न लभ्यते अर्थात सर्वं लभ्यते। येनैकेन जगत् सर्वम् अप्रमेयेन पूरितं तद् ज्ञात्वा मुच्यते क्षिप्रं घोरात् संसारबन्धनात्। तो येन एकेन सर्वम् अप्रमेयेन यत् सर्वं जगत् षडध्वात्मकं जगत् पूरितं व्याप्तं तद् ज्ञात्वा क्षिप्रं घोर संसार बंधनात् विमुच्यते। क्षिप्रं नाम निमिषमात्रम् अपि यदि कश्चित् एवं जानाति स तत्क्षणात् मुक्तः भवति। तद् ज्ञात्वा तत्त्वत्रय विनिर्मुक्तं शाश्वतं चाचलं ध्रुवम्। तत्त्वत्रयम् अत्र नरशक्तिशिवाख्यं तत्त्वत्रयम्। शाश्वतं चाचलं ध्रुवं दिव्येन योगमार्गेण दृष्ट्वा भूयो न जायते। सर्वेन्द्रिय विनिर्मुक्तम् अवेद्यं चाप्यनामयम्। परमात्मस्वरूपं तु सर्वोपाधि विवर्जितं चैतन्यम् आत्मनोरूपं सर्वशास्त्रेषु कथ्यते। चैतन्यम् आत्मा इति शैवानाम् आदिमं सूत्रम् एतत्। चैतन्यमात्मा ज्ञानं बन्धः चैतन्यमात्मा द्वितीयं सूत्रम्। श्लेष पक्षे प्रथमः सूत्रम्। तो तत्तत्रयं नरशक्तिष्वाख्यं तत्तत्रयं शाश्वतं विवर्ता वाद इव नासत्य विभक्ता अन्य रूपोपग्राही। तत्तत्रयं तत्त्वत्रय विनिर्मुक्तम्। नरशक्तिशिवाख्यं तत्त्वत्रयात् विनिर्मुक्तः शाश्वतं विवर्त इव नासत्य विभक्ता अन्य रूपोपग्राही। अत्र विवर्तवादे असत्य विभक्त अन्य रूपोपग्राही शाश्वतत्वं न भवति। तो अत्र ये परमते अनभिज्ञेन एवं प्रोक्तम्। असत्य विभाग विभक्ता अन्य रूपोपग्राही शाश्वतं न भवति, अर्थात शाश्वतं काल परिच्छिन्न प्रतियोगित्वं शाश्वतं न भवति, किंतु वस्तुगत्या एव शाश्वतत्वं हि नाम कालत्रय अबाध्यत्वाभावः। तो अत्र विवर्तवाद इव नासति। विवर्त नाम विवर्तते काल, तत्र ज्ञानाधिकरण क्षणादि शास्त्रार्थ अत्र वर्तते। तत्र इमे परितुष्टाः। अचलम अपरिणामी। अचलम अपरिणामी। अचलम नाम अधिष्ठानभूतं यस्मिन् सर्वम् आरोपितम्। अपरिणामी नाम अपरिणामः भवति परिणामे शाश्वतं च अचलं ध्रुवम्। अपरिणामी भवति अविकारी। ध्रुवं नित्यम् इंद्रिय विनिर्मुक्तम् अनामयम् इति मायेन्द्रिय अनावृतम्। नित्यं शाश्वतम् अचलं ध्रुवं नित्यम्। इंद्रिय विनिर्मुक्तम् अनामयम् इति इंद्रियादि विनिर्मुक्त इंद्रियाणामेव तत्र आमय व्याध्यादि प्रसंगे इंद्रियाणामेव वैकल्यं भवति। अनामयं मायेन्द्रिय अनावृतम्। माया इंद्रियादिभिः न आवृतं, न माया इंद्रियादीनि यस्य आवारकं न सन्ति। अवेद्यञ्च दिव्येन योगमार्गेण दृष्ट्वा भूयो न जायते। योगमार्गेण
दिव्येन योगमार्गेण विकल्पहानोन्मिषद् अविकल्प विमर्श अवष्टम्भोपायेन। योगमार्गः अत्र किं विकल्पक्षयः, तत्र विकल्पक्षयादि सर्वासाम् एव अत्र उपायानाम् अत्र प्रासंगिकत्वं। विकल्पहानेन विकल्प हानेन उन्मिषद् अविकल्प विमर्शः यद्भवति तस्य अवष्टम्भः, तस्मिन् यत् स्थितिः भवति तस्य ग्रहणं यत् भवति दृष्ट्वा साक्षात्कृत्य न पुनर्जन्म इति, अर्थात् सर्वेन्द्रियविनिवृत्तं दृष्ट्वा भूयो न जायते, तस्य पुनः जन्म न भवति। मृतो हि को यस्य पुनर्न जन्म, जातो हि को यस्य पुनर्न मृत्यु। तो एवं सा जन्म मृत्यु परंपरां अतिवर्तते, अतीयेति। परमात्मस्वरूपं तु सर्वोपाधि विवर्जितं चैतन्यम् आत्मरूपं सर्वशास्त्रेषु कथ्यते। तस्य कथं तो भूयो न जायते, अत्र ये प्रथमं यत् प्रोक्तं शरीरस्य यत् शरीरस्य रसायनादि प्रयोगेन प्रोक्तं सुचिरस्थिरीकृतदेहः, स्थिरीकृतस्यपि देहस्य मृत्युरवश्यं भावि, तदनन्तरं तस्य मृत्युजन्म न भवति, अर्थात् तस्य मोक्षः भवति। तो एवं दृष्ट्वा भूयो न जायते सर्वेन्द्रिय विनिर्मुक्तम् अवेद्यं चाप्यनामयम्। अवेद्यं सर्वस्य वेत्ता न च कश्चित् वेत्ता इति अन्यत्रापि प्रसिद्धं। सर्वे अवेद्यं चाप्यनामयम्। अनामय इत्यस्य अर्थः इन्द्रियादि माया इन्द्रियादिभिः अनावृतम्। एवम् आणवेन शाक्तेन शाम्भवेन चोपायेन आसादितं परमं तत्त्वं मुक्तिदं न केवलम् इहैव उपादेयमुक्तं यावत् शास्त्रेषु इत्याह। तो एतावता यत् अष्टाङ्गयोगस्य तत्र अस्वीकारः विद्यते, तदनन्तरं योगाङ्गानां स्वमतानुसारेणैव परिभाषा कृतम्। एवं विधेन योगेन, तत्र अष्टाङ्गयोगेन नहि किन्तु समाधिः नाम शक्तिपातेन समाधिलाभः भवति। सर्वान्ते समाधिः किम् इति विवेचनावसरे समाधिः भवति आणवेन शाक्तेन शाम्भवेन चोपायेन आसादितं परम तत्त्वम्। आसादित समाधिः तेन च तया च समाध्या परमं तत्त्वं येन आसादितं तद्भवति मुक्तिदं न केवलम् इहैव उपादेयमुक्तं यावत् सर्वशास्त्रेषु इत्याह। केवलम् अस्मिन्नेव नेत्रतन्त्रे यद्वा अस्मिन्नेव प्रसङ्गे तत् मोक्षाय न भवति, किन्तु सर्वत्र आगमेषु आगमानुसारी तन्त्रेषु सर्वत्र अनया एव रीत्या मोक्षः भवति। परमात्मस्वरूपं तु ग्रन्थः वर्तते, परमात्मस्वरूपं तु सर्वोपाधि विवर्जितं चैतन्यमात्मनोरूपं सर्वशास्त्रेषु कथ्यते। सर्वशास्त्रेषु आत्मा चैतन्यमेव भवति। अब सर्वशास्त्रेषु तत्र मीमांसकैकदेशिनः तत्र जडः भवति, अणुः भोक्ता एव कर्ता न तु कर्ता, और अन्यत्र केचित्सु वैशेषिकादिषु अपि जडः भवति, जडात् उत्पत्तिर्भवति। किणुवादिभ्यः मादकादिवत् किणुवादिभ्यः मादकत्वादिवत् यद्वा गोमयादिभ्यः मशक इत्यादीनां यथा विपत्तिः भवति, मशकादीनां कृमि इत्यादीनाम् उत्पत्तिर्भवति, तदैव जडत्वं भवति। तो साधारणतया तत्सर्वं येषां किं भवति अजडप्रमात्रसिद्धिः इति नामधेये ग्रन्थे तत्सर्वं प्रत्याचष्टं, तत्सर्वं निरसितम्। अत एव सर्वशास्त्रेषु आत्मनः रूपं चैतन्यम् एव मन्यते। यदि चैतन्यं जडः पंचमहाभूतात्मकं तर्हि पृच्छ्यते तेन भूतेन किं वाच्यं प्रश्नेऽस्मिन् को भवान् इति। यदि आत्मा जडः
आत्मनः नैयायिकानां मतम् अपि अत्र न स्वीक्रियते। आत्मा भावपदार्थः, तो आत्मा पदार्थः अत्र न भवति। इत्यादि प्रकाशकः यः आत्मा भवति, यद्वा सुप्रकाशात्मा शिवः एव स्वात्मा स्वात्मा भवति चैतन्यं, तस्य परमात्मस्वरूपं तु सर्वोपाधि विवर्जितम्। तो परमात्मनि परमात्मनः या उपाधिभिः अवच्छेदकैर्विशेषेण, तत् यथा अस्माभिः अधीतं षट्त्रिंशत् तत्त्वसन्दोहे स्वातंत्र्य शक्ति इच्छा शक्ति आरभ्य तत्र यत् पृथ्वी पर्यन्तं यत् प्रसरः भवति तस्य सोपाधिकत्वं परमेश्वर एव तत्तत् रूपं विभर्ति, अतएव तत्र सोपाधिकत्वं सुप्रकाशात्मनः परमेश्वरस्य निरुपाधिकत्वं। सर्वोपाधि विवर्जितं चैतात्मनः चैतन्यम् आत्मरूपं सर्वशास्त्रेषु कथ्यते। अतएव शिवोऽहम् अद्वितीयोऽहम् इति तात्विक समाधि निर्णयावसरे उक्तम्। तत्र तात्विक इति पदस्य ये किं भवन्ति, ये शुद्धद्वैतवादिनां तात्विकत्वम् अत्र तेन तत्र भ्रमः मा भूत्। शुद्ध चैतन्य नहीं, शुद्ध द्वैतवादिनः भवन्ति मध्वादयः, तेषां यत् तात्विक समाधि निर्णयावसरे उक्तं, तात्विक वस्तुतः समाधि वस्तुतः ये येषाम् आगमोक्तानां यमनियमादीनाम् अनुष्ठानानन्तरं शक्तिपातेन या समाधिर्भवति, तत्र समाधिस्थः शिवोऽहम् अद्वितीयोऽहम् इति एवं प्रत्यभिजानाति। सर्वशास्त्रेषु च एतत् कथ्यते, न तु क्वचिदेव इत्यनेन सिद्धान्तानामपि रहस्यद्वयसारता अन्तः सम्भवन्ति। सिद्धान्त ये शैव सिद्धान्त अत्र अभिप्रेतम्। सर्वशास्त्रेषु नाम सिद्धान्तेपि शैव सिद्धान्तेपि आत्मनः चैतन्यात्मकत्वम् एव तावत् अभिप्रेतम् अस्ति। रहस्यद्वय सारता अन्तः सम्भवन्त्यपि गाढ़ प्ररूढ़ सांसारिक द्वैत वासनानां न स्फुटीकृता। यदि एवं तर्हि सर्वेभ्यः एवं विधः ज्ञानं कथं नोत्पद्यते। तो सर्वशास्त्रेषु एतत् कथ्यते, न तु कश्चिदेव इत्यनेन सिद्धान्तानामपि रहस्य अद्वयसारता। यद्यपि शैव सिद्धान्ते रौद्र इत्यादिषु शिवाद्वैतं द्वैताग्रह पूर्वकम् एव शिवतुल्यता यद्वा शिवभावः किञ्चित् व्यवहितं भवति, तत् साक्षात् शिवोऽहम् अद्वितीयोऽहम् इति तत्र नानुभूयते। शिवेन ऐक्योऽहम् सभवति सभवति सव्रजति शिवलोकम रुद्रतुल्यस्तथात्र। सिद्धांत शैव सिद्धांते रौद्र इत्यादि ग्रंथ शास्त्रेषु सभवति सव्रजति शिवलोकम रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रमान् कीर्तिमाश्च। एवं तत्र रुद्रतुल्यत्वं प्रोक्तम्। अंतः संभवन्त्यपि गाढ़ प्ररूढ़ सांसारिक द्वैत वासनानां न स्फुटीकृता। यतो हि सिद्धांते रौद्रे और पाशुपते येषु mateषु सांसारिक द्वैत वासना अत्यधिकं प्रगाढ़ं भवति प्ररूढ़ं भवति। अतएव तत्र शिवाद्वैतं न स्फुटीकृतं। तत्र किं शिवोऽहम् इत्यादि समाधिः समाधिशक्तिपातेन समाधिः एवं विधा समाधिः तत्र न भवति। तत्र भवति कीदृशी संप्रज्ञात असंप्रज्ञात निर्बीज सबीज सवितर्क निर्वितर्क इत्यादि समाधि भेदाः सन्ति। अन्यत्रापि पाशुपत रौद्र सिद्धान्तादिषु अपि एवमेव वहनीयम्। यथोक्तं कुलपञ्चाशिकायां यन्नास्ति सर्वलोकस्य तदस्तीति विरुध्यते निगद्यते यदा देवी हृदयेन प्ररोहति
एतस्मात् कारणात् देवी देवताभिप्रगोपितं तेन सिद्धेन देवेशि किं न सिद्ध्यति भूतले। अत्र अस्य सिद्धान्तस्य शिवाद्वय भावस्य आत्मनः चैतन्य रूपत्वम् और आत्मनः स्वप्रकाशात्मनः शिवस्य स्वात्मरूपत्वं देवताभिः गोपितम्। परोक्षैव प्रिया हि देवाः उपनिषत्स्वपि वर्तते। यन्नास्ति सर्वलोकस्य तदस्ति इति विरुध्यते। निगद्यते यदा देवी हृदयेन प्ररोहति। यत् सार्वजनीनं बोधगम्यः विषयः यन्नास्ति तदस्ति इति विरुध्यते। तो तेन यत् साधारणतया सार्वजनीनं यः विषयः द्वैत प्रपंचे सत्यत्वबुद्धिः यद्वा द्वैतबुद्धिः तत्सर्वं यत् सहजं भवति सर्वेषु तेन तत्र विरोधः समायाति। निगद्यते यदा देवी, तो यदानीं यत् प्रगाढ द्वैतवासना प्ररूढानां हृदये यदि अद्वैततत्त्वं कश्चित् स्थापयेदपि कश्चित् उपदिशेत्, निगद्यते यदा देवी हृदयेन प्ररोहति तेषां कृते हृदयंगमः न भवति विषयः। यतो हि ते वासनया ते हि ये ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणः इत्यादिवत् प्रतिबन्धानां क्षये असति ज्ञानवार्ता न रोचते। अन्यत्र योगवासिष्ठेऽपि लिखितं महापापवतां देवी ज्ञानवार्ता न रोचते। एतस्मात् कारणात् देवी देवताभिः प्रगोपितं तेन सिद्धेन देवेशि किं न सिद्ध्यति भूतले। तो एतस्मात् कारणात् ये सार्वजनीतं विषयः नास्ति, सर्वेभ्यः यद् ज्ञायते तद् विरुद्धं वर्तते। और यत् यदि द्वैतवासना प्ररूढ अंतःकरणवतां हृदयेन तत एव समस्त शैव शास्त्र सार संग्रह रूपेषु शिवसूत्रेषु चैतन्यमात्मा इति प्रारंभ एव उक्तम्। चैतन्यम् आत्मा इति आदिमं सूत्रम्। त्वं भूतमपि चैत एतदात्मनो रूपं निर्मलं न भवेत् देवी यावत् शक्त्या न बोधितम्। तो निर्मलम एतद् आत्मनो रूपं, यदि ये तो केवलं ज्ञानं तत्र केवलं वचनम् एव एतद् चैतन्यम् आत्मा। कथं ये वचोभिरेव उक्तं चैतन्यम् आत्मा। यदा कश्चित् पञ्जरे बद्धः कीरः शुकः वचोभिः उच्यते अहं मुक्तः मुक्तोऽहं मुक्तोऽहं, तेनैव मुक्तः न भवति। तो एवं भूतमपि चेत् एतदात्मनो रूपं शैवी मुखमिहोच्य निर्मलं न भवेत् देवी यावत् शक्त्या न बोधितं। निर्मलं न भवेत्, आणव मायेय कार्मण मलेभ्यः मलान् न जहाति यावत् शक्त्या न बोधितं। शक्तिः ये शिवस्य या शक्तिर्वर्तते सा शक्तया यावत् न बोधितं तत्तन्त्रसारे केचन शक्ये गुरोः उपसदनात् पूर्वमेव जानन्ति भक्त्यातिशयेन ते शक्ति दीक्षिताः इति तेषां संज्ञा भवति। तत्र दीक्षा प्रकरणं स्मर्यते तन्त्रसारः। येषां सर्वेषां शैवागमशास्त्राणाम् अन्योन्य सम्बन्धः वर्तते। तन्त्रसारे यदस्माभिः अधीतं ते शक्ति दीक्षिताः, ते शक्त्या दीक्षिताः। शक्त्या दीक्षिताः यावत् शक्त्या न दीक्षिताः तावत् तत् अनेनैव ज्ञानमात्रेणैव नैर्मल्यं न भवति इति शैवी मुखं विहोच्यते इति विज्ञानभैरवभट्टारकादिनीत्या परमेश्वरस्यैव शक्त्या भासात्मनो अणोः स्वरत्ता प्रवेशनया अणुत्वं निमज्य परमशिवत्वम् उन्मील्यते।
तो ये परमेश्वरस्य शक्त्याभासात्मनः अणोः संकुचितस्य अपरप्रमातुः मायाप्रमातुः स्वस्फुरता प्रवेशनतया इदानीं स्वस्फुरतायां प्रविशति तत्र प्रवेशेनैव तस्य अणुत्वं वियति। अणुत्वं निमज्य परमशिवत्वम् उन्मील्यते। तो तत् कथं भवति? शक्त्याभासात्मनः शक्त्या यदानीं प्रबोध्यते यावत् शक्त्या न बोध्यते ननु दीक्षया अभिव्यक्त शक्त्या शिवत्वा अपि मुक्त शिवा भिन्ना एव परमशिवात् तत् कथं परमात्मस्वरूपैक्यम् आत्मचैतन्यस्य उक्तं मिथ्याशंकां शमयति। दीक्षया अभिव्यक्त शिवतया शिवत्वा अपि मुक्ता शिवा भिन्ना शिवा अभिन्ना एव परमशिवा। अत्र भिन्ना एव या अभिन्ना एव कीदृशः श्लेषः किं भवति? शिवा भिन्ना तत् कथं परमात्मस्वरूपैक्यम् आत्मचैतन्यस्य उक्तं? दीक्षया अभिव्यक्त येषां शिवत्वम् अभिव्यक्तं तेपि परमशिवात् भिन्ना एव। तो परमात्मस्वरूपैक्य आत्मचैतन्यस्य उक्तं कथम् उक्तं परमात्मस्वरूपं? ये शंका कश्चित् भवेत् चेत् दीक्षा ज्ञानादिना शोध्यम् आत्मानं चैव निर्मलं ये वदन्ति न चैवान्यं विन्दन्ति परमं शिवं तात्मोपासकाः शैवे न गच्छन्ति परमं पदम्। निर्मलं न भवेत् देवी यावत् शक्त्या न बोधितं दीक्षा ज्ञानादिना शोध्यम् आत्मानं चैव निर्मलम्। तो पुरा ये वदन्ति न चैव अन्यं विन्दन्ति ये पुरा ये अस्मात् पूर्वमेव ये आत्मोपासका आत्मेत्येव उपासीत यद्वा शांत तज्जलानित्युपासीत आत्मन ये अहंग्रहोपासीना आत्मोपासका अहंग्रहोपासकाः ते शैवे परमं पदं न गच्छन्ति। तत्रापि उपासनायाः विरोधः वर्तते। नैदं यदिदमुपासते इति उपनिषदाः तल्वकारशाखीयाः यत् कथयन्ति तद्वदिहापि आत्मोपासका ये वदन्ति न चैवान्यम् आत्मानं चैव निर्मलं दीक्षा ज्ञानादिना ये निर्मलम् आत्मानं संशोध्य यः पाशबद्धो भवेत् जीव पाशमुक्तः सदाशिवः। तो यावत् पाशबद्धः तावत् सदाशिवः नास्ति। यदानीं पाशविमुक्तः तदानीं सदाशिवः भवति। न तैव सदाशिवात् अस्य अभेदः नास्ति। तो पाशबद्धः जीवः यदानीम् अहं सदाशिवः इति उपासनां करोति ते शैवे न गच्छन्ति परं पदं। ते स्वात्मा भेदेन स्वप्रकाशात्मानम् अधिगन्तुं न शक्नुवन्ति। दीक्षा ज्ञान योगचर्याभि शोध्यम् आत्मानं निर्मलम् अन्यमेव परम शिवात् व्यतिरिक्तमेव वदन्ति न तु परमशिवं विन्दन्ति परमशिवरूपं न साधयन्ति ते आत्मोपासकाः शुद्धात्मतत्त्वाराधकाः शैवे यत् परमं पदं परमशिवपदं तत् न गच्छन्ति नाप्नुवन्ति। ये किं य उदरमन्तरं कुरुते यथ तस्य भयं भवति यथा उपनिषत्सु भेदाग्रहपूर्वकम् उपासनायाः अनादरः प्राप्यते तद्वत् आगमेषु ये केवलम् आराधनां केवलम् असौ अन्यः न स वेद पशुरेव हि स यथा देवानां पशुः भवति तद्वत् स पशु एव तावत् भवति। तस्य शिवात्मैक्यज्ञानं न भवति न गच्छन्ति परं पदम्। अवदित्वा परत्वं शिवत्वं कल्पितं तु यैः तात्मोपासका शैवे न गच्छन्ति परं शिवम्।
परम तत्वम शिवत्वम, ये परम तत्वम अविदित्वा ये शिवत्वम कल्पयन्ते। परम तत्वम अविदित्वा एव ये परम तत्वम कथम ज्ञायते? परम तत्वम पृथ्वीमारभ्य शिवपर्यन्तम यत् षट्त्रिंशत् तत्त्वात्मकं प्रपंचम वर्तते तस्य परदरं परम तत्वं शिवः इति ये अविदित्वा तत्वादि ज्ञानाभावात् यैः एवं न ज्ञातं, ये केवलं शिवत्वं कल्पितं तु यैः शिवत्वं केवलं कल्पितं त आत्मोपासका शैवे ते आत्मोपासकाः आत्म इत्युपासीत यद्वा ते उपासनायां निरताः सन्ति तेभ्यः स्वात्मा भेदेन अभ्युपगतिर्न भवति। एतदेव भङ्ग्यन्तरेण स्फुटयति यदा तु परमाशक्ति सर्वज्ञादिगुणान्विता आपादादिविकासिन्या न विकास्येत निर्मला तावन्न निर्मलो ह्यात्मा बद्धः शैवे तदुच्यते। तो ये न गच्छन्ति परमं शिवं परमं पदम् इति उक्त्या तावत् किं भवति? ते बद्धाः एव मन्यन्ते। बद्धाः कियतवधिका बद्धाः? यदा यावत् परमाशक्तिः सर्वज्ञादिगुणान्विता, सर्वज्ञत्व सर्वनित्यतृप्तिः और अनादिबोधित्वम ऐश्वर्यम नित्यमलुप्त दृक्शक्ति धामता इति सर्वज्ञादिगुणान्विता या परमाशक्तिः आपादादि विकासिन्या न विकास्येत निर्मला। आपादादि विकासिन्या पादाः पादांगुष्ठे कालाग्निरुद्रः भवति और शिरसि मूर्धि द्वादशान्ते भवति शिवः। तावत् यस्य तस्याः शक्तेः यावद् विकासः न भवति तावत् न निर्मलो ह्यात्मा बद्धः शैवं शैवे तदुच्यते। और तावत् तस्य शोधनं न भवति, अध्वशोधनं विना एव ये स्वमनसा कल्पितं शिवं स्वात्मा भेदेन अभ्युपगच्छन्ति तेपि बद्धा एव। तावत् बद्धः शैवं तदुच्यते, तावत् सा बद्धः मन्यते। अच्छा जी। ओम द्वारेशानवरन्ध्रगा हृदयगो वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकं स्वाधारशक्त्यात्मकं चिद्देवोऽथ विमर्शशक्तिसहितः षाड्गुण्यमङ्गावलिः लोकेशः कर्णानि यस्य महिमा तं नेत्रनाथं स्तुमः। किञ्चित् ऐर्वज्ञसंहिता औचित्यते। अद्य दिवाकर जी, अद्य सप्तमी वर्तते षष्ठी वा? अद्य सप्तमी वर्तते और सूर्यास्तादनन्तरम् अष्टमी। श्वः अष्टमी सम्पूर्णं वर्तते। सायाह्ने अष्टमी भविष्यति, नवमी वा? स्वदिवसे नवमी वर्ति। अष्टमी उदयातिथि अष्टमी नास्ति। उदयातिथि अष्टमी ओम सशंखचक्रं सकिरीटकुण्डलं सहारवक्षस्थलकौस्तुभस्त्रियं सपीतवस्त्रं सरसीरुहेक्षणं नमामि विष्णुं शिरसा चतुर्भुजम्। यः चतुर्वर्णानां धर्माणां विषये इदम् आश्रमादि विषयः और तत्र केसन्ती में आत्मज्योति प्रज्ञा प्रासादमारूढ़ विमुक्तः सर्वतो जनैः भूमिष्ठान् इव शैलस्थान् पश्यन् सर्वान् अवस्थितान्। अर्थात करुणया यह सन्न्यस्य सर्वकर्म संन्यासपूर्वकं ज्ञाननिष्ठया स्थितः यतिः स कथं भवति? शैले स्थे सौध पर्वतशिखरे स्थित्वा यथा भूमिष्ठान् अवलोकयति तत् सर्वान् अवस्थितान्। कैश्चित् मूक इति प्रोक्तः, कैश्चित् धीर इति ईप्सितः, कैश्चित् कहस्विदिति प्रोक्तः, कैश्चित् घोर इति रीतः। उपेक्षा करुणा मैत्री मुदितालिंगितः सदा विकच विवेक बोध संतोषेर नित्यं परिजनैर्वृतः।
यतोहि एकाकी भवति, यतिर्भूत्वा एकाकी एकाकी मुंडो परिग्रही शुचिरद्रोही एकाकी केनाप्यसहायेन भवन्ति यतयः। तो ईदृशः तुष्टिसम्पूर्णः धर्मैरिदृग्गुणैर्युतः स सन्यासी परमपुरुषोपासनात् मोक्षं प्राप्नोति। प्रदीपैव शान्तार्चि यः अधीतम् अस्माभिः। षोडशोऽध्यायः। रक्षा तदधिकारी विषयः। इदानीं रक्षोघ्नत्वं भगवतः सुदर्शनस्य स्वमृते विष्णुसङ्कल्पं रक्षान्या न विधीयते वस्तुनिष्ठसमर्थस्य सुदर्शनात्मकत्वं। पठ्यताम्। या सा दिव्या क्रियाशक्ति या सा दिव्या क्रियाशक्तिर्विष्णुशक्त्यंश संभवा सुदर्शनाह्वया देवी सर्वकृत्यकरी विभोः तन्मयं विद्धि सामर्थ्यं सर्वकृत्य इत्यनेन पञ्चानां कृत्यानां ग्रहणं स्यात्। तन्मयं विद्धि सामर्थ्यं सर्वं सर्वपदार्थजं तत्त्वानां तात्विकानां च चेतनात्मनां प्रमाणानां विचित्राणां भावाभावयुगस्य च धर्मस्यार्थस्य कामस्य मुक्तेर्बन्धत्रयस्य च यद्यत् स्वकार्यसामर्थ्यं तत्तत् सौदर्शनं वपुः। प्रमाणानां विचित्राणां प्रमाणानां भावस्य अभावस्य भावाभावयुगस्य च भावस्य अभावस्य च युगः युगलं धर्मस्य अर्थस्य कामस्य मुक्तेः बन्धत्रयस्य बन्धनस्य यद्यत् स्वकार्यसामर्थ्यं भवति तत्तत् सौदर्शनं विभुः। अर्थात् तत्तत् सुदर्शनात् भगवतः सुदर्शनात् विनिसृतं सुदर्शनेन प्रेरितम् इति अस्य अर्थः। शस्त्रास्त्रव्यूहस्य रक्षा साधनत्वम् मुक्ता शस्त्रास्त्ररूपादे विष्णुः संकल्पविक्रिया यया देवो जगन्नाथः काले काले जनार्दनः अवतीर्याथवाविश्य भूतानि अथवा विष्णु भूतानि लघयेत् लङ्घयेत् ध्रुवम् इति। भूतानि ललयेत् ध्रुवम्। अस्य हिन्द्याम् अनुवादः पठितम्। जैसा कि हम पहले आए शस्त्र और अस्त्र के रूप में विष्णु संकल्प की जो विक्रिया है वो इस जगत की उसी प्रकार रक्षा करती है जिस प्रकार जगत के स्वामी भगवान विष्णु समय समय पर अवतार लेकर अथवा प्राणियों में आविष्ट होकर जगत के भार को हल्का करते हैं। लघयेत् लघुतां नयेत् लाघवं लघयेत् इति ईयसुन् प्रत्ययः विद्यते। लघयेत् मंत्रग्रामस्य रक्षासाधनत्वं नाना मंत्रमयी चान्या यंत्रकोश विचित्रिता वेदतंत्रो भयोद्भूता नाना प्रसवशालिनी साक्षात् विष्णु क्रियाशक्ति शुद्ध सन्मयी परा। शस्त्रव्यूहस्य रक्षकत्वं भवति तद्वैव मन्त्राणाम् अपि रक्षकत्वं भवति। शस्त्रादिभ्यः यदा रक्षा भवति तद्वद् मन्त्रमयीपि रक्षा भवति। यन्त्रादि निर्माणेन अपि रक्षा भवति। रक्षोघ्न इति तेषां मन्त्राणां रक्षोघ्नमन्त्राः इति उच्यन्ते। मन्त्रमयरक्षायां ब्राह्मणस्य एव अधिकारः। क्षत्रियस्य शस्त्रादिभिः रक्षा भवति तद्वत् ब्राह्मणेभ्यः पुरा ब्राह्मणाः शस्त्रादि असिजीविनः न भवन्ति स्म। ब्राह्मणेभ्यः शस्त्रग्रहणं न क्रियते स्म। तेषां रक्षा मन्त्रबलेनैव भवति। मंत्रमय रक्षायां ब्राह्मणस्यैव अधिकारः।
सर्वतत्त्वार्थपारज्ञः सर्वविद्याविशारदः अस्कन् नित्यं नैमित्तिकः शुद्धाभिजनसम्मतः त्रिशुक्लो निस्त्रिसन्देहः षट्कर्म विधिपारगः ब्राह्मणो ब्रह्मयोनिस्थः स्वदारनिरतशुचिः अधिकुर्यात् क्रियाशक्तिं विष्णोर्मन्त्रमयीं पराम्। अस्कन्न अस्कन्न अस्कन् नित्य नैमित्तिकानां अतिक्रमणं न कुर्वन् नित्य नैमित्तिकेषु निरताः निरतः शुद्धाविजनसम्मतः तत्र ज्ञाति बान्धवेषु ये अरतिर्जनसंसदि जनसंसदि इत्यस्य अर्थः भगवता भाष्यकारेण कृतं शास्त्र संस्कार शून्य जनतायाः संसदि अरतिः संस्कार शून्यानां संसदि विरतः स्यात् शुद्धाविजनसम्मतः तेभ्यः सम्मतः त्रिशुक्लः त्रिशुक्लः तेषाञ्चित् मते उपवीतं वासांसि ऊर्ध्वपुण्ड्रं त्रिपुण्ड्रं वा त्रिशुक्ल इति मन्यते। अत्र विद्या कर्म और योनि दट हिंदी और निस्त्रिसन्देहः त्रिप्रकारः सन्देहः यस्य नास्ति संशयः ये प्रमाणगत प्रमेयगत यद्वा निस्त्रिसन्देहः त्रिसन्देहः वर्ज्यः निस्त्रिसन्देहः इत्यस्य किम् एकादशमः हिन्द्यां पठ्यताम्। 3 प्रकार के संदेह भ्रम प्रमाद विस्मित रूप त्रिदोष से रहित है। भ्रम प्रमाद विस्मृति होगा विस्मृति रूप है विस्मृति रूप संदेह त्रिसंदेह त्रिशुक्लः विद्या कर्म और विद्या कर्म और योनि योनि। अच्छा त्रिशुक्ल विद्या कर्म योनि इत्यनेन त्रिशुक्ल श्रवण षट्कर्म विधिपारकः ब्राह्मणों षट्कर्मार्जन अध्ययन अध्यापन यजन याजन प्रतिग्रह ग्रहण त्याग। ब्राह्मणो ब्रह्मयोनिस्थः स्वदारनिरतः शुचिः ब्रह्मयोनि गायत्री भवति यद्वा ब्रह्मयोनिः गायत्री एव भवति ब्रह्मयोनेन नमोस्तुते। ब्राह्मणो ब्रह्मयोनिस्थः स्वदारनिरतः शुचिः परदाराभिमर्शादिभ्यः विरतः अधिकुर्यात् क्रियाशक्तिं विष्णोर्मन्त्रमयीम्। अत्र ब्राह्मणी गर्भः समुत्पन्ना इत्यर्थः हिंदी व्याख्या वर्तते। अच्छा ब्रह्मयोनि ब्राह्मण ब्राह्मणी ब्राह्मणी अधिकुर्यात् ब्रह्मयोनिस्थः स्वदारनिरतः शुचिः अधिकुर्यात् क्रियाशक्तिम् एवं स एव विष्णोर्मन्त्रमयीं पराम् अधिशक्तिं क्रियाशक्तिः इत्यस्मिन् अधिकृता स्यात्। ब्राह्मणस्यापि राजा अनवष्टब्धस्य रक्षायाम् असामर्थ्यम्। राजा अनवष्टब्धस्य यदि राजभिः राजकर्मणि यः व्यापृतः राजभिः रुद्धः तद्व्यतिरिक्तस्य स्वतन्त्रस्य ब्राह्मणस्य रक्षायाम् असामर्थ्यम्। ब्राह्मणो नानवष्टब्धस्
तया कार्यं यहारहति अवष्टभ्यतुराज राजानं जगतोऽर्थे तया चरेत्। ब्राह्मणो न अनवष्टब्धः, ब्राह्मणस्य अवष्टब्धः कारागृहादौ तस्य अवष्टम्भः न स्यात्। तया कार्यं यहारहति, तेन कार्यं यहारहति, तस्य ब्राह्मणस्य कस्मिंश्चित् येषु कर्मसु रक्षा इत्यादि कर्मसु ब्राह्मणेन मंत्रप्रयोगः कारयेत् ब्राह्मणेभ्यः। अवष्टभ्यतु राजानं जगतोऽर्थे तया चरेत्। तया रक्षया राजानम् आश्रय, अतः राजा का अवष्टभ्यतु राजानं जगतोऽर्थे तया चरेत्। अवष्टभ्य वशीकृत्य, आश्रय, आश्रय अर्थ हिंदी अतः राजा का आश्रय लेकर ही संसार की भलाई के लिए हम इस मंत्र शास्त्र का आश्रय ले। राज प्रशंसा। राजा हि परमं भूतं सर्वदेवमयो विभुः, क्रियाशक्तेरधिष्ठानं वैष्णव्या भगवन्मयः। मूर्धतो हि पुरा देवो राजानमसृजत् प्रभुः, मूर्धाभिषिक्तस्तेनासो सर्वभूतोपरि स्थितः। द्विगुणो ब्राह्मणो राजा वेदशास्त्रेषु गीयते। राज प्रशंसा। अत्र राजानां मूर्धाभिषिक्तस्यैव प्रशंसा भवति। अत्र भाष्ये वर्तते यत् यत् आन्ध्रेषु राजा क्षत्रिय सामान्यं सर्वेपि क्षत्रियाः राजानः इति उपाह्वा भवन्ति द्रविड आन्ध्रेषु। तद्वत् अत्र नहि, अत्र राजा इति पदेन केवलं मूर्धाभिषिक्त एव राजा। तत्र राजा बहवः सन्ति, सर्वेपि क्षत्रियाः राजा। राजा हि परमं भूतं सर्वदेवमयो, ततो तर्हि एव एकवचन निर्देशः। राजा परमं भवति, दक्षिणे तु न भवति। मंडल ब्राह्मणोपनिषद शताध्वानीय ब्राह्मणस्य मंडल ब्राह्मणोपनिषदि तत्र वर्तते। मंडल ब्राह्मणे राजा मनुष्येषु मनुतमः भवति, मृतवागा क्षिप्रसेनं जनयति, क्षिप्रश्येनं जनयति, मनुतमः भवति, अन्यतमः। राजा हि परमं भूतं सर्वदेवमयो विभुः, क्रियाशक्तेरधिष्ठानं वैष्णव्या भगवन्मयः। स राजा एव भगवन्मयः। यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसंभवम्। तत् राजानः भवन्ति। मूर्धतो हि पुरा देवो राजानम् असृजत् प्रभुः, मूर्धाभिषिक्तस्तेनासो सर्वभूतोपरि स्थितः। यतो हि प्रभो भगवान् मूर्धि स्थानात् ललाटात् राजानम् असृजत्। तेनैव यदि राजा मूर्धाभिषिक्तः स सर्वभूतोपरि स्थितः, सर्वेषां मन्यतमः। द्विगुणो ब्राह्मणो राजा, वेदेषु शास्त्रेषु ब्राह्मणः राजा द्विगुणः ब्राह्मणः भवति। इदानीं भगवतः परशुरामेण संहारितः सहस्रार्जुनः, कार्तवीर्यार्जुनः कः मारितः? तो तस्य पिता जमदग्निः ऋषिः तमति, राम राम महाबाहो भवान् पापमकारषीत्। राज्ञो मूर्धाभिषिक्तस्य वधः ब्रह्म वधात् गुरुः। मूर्धाभिषिक्तस्य राज्ञः वधात् ब्रह्महत्यातः अपि गुरुः। तर्येव कथ्यते द्विगुणो ब्राह्मणो राजा वेदशास्त्रेषु गीयते। राजा द्विगुणः ब्राह्मणः, द्विगुणितः ब्राह्मणः भवति। अत्रापि ये अस्मत्कुलीना राजानः भवन्ति तेषां नियमः एषः, परदेवतोपासनया सदैव ब्रह्मभावाभिलाषः।
राजद्वेषां दृष्टादृष्टयोः प्रत्यवायः। राजद्वेषः न करणीयम्। अस्माकं क्रमे राजा तत् समानपुरुषेण यत् आज्ञापितं तस्य उल्लङ्घनेन श्री नश्यति, श्रीहानिर्भवति। यस्तु तं द्वेष्टि सम्मोहात् स हरिं द्वेष्टि दुर्मतिः, यो हरिं द्वेष्टि सम्मोहात् स लक्ष्मीं द्वेष्टि मानवः। नवः लक्ष्म्या द्वेष्टा तु दुर्मेधः, सर्वमेधेषु हीयते। धर्मेषु सभ्रष्ट सर्वलोकेभ्यः, सर्वदेव बहिष्कृतः, अप्रतिष्ठे तमस्यन्धे, समास्तिष्ठ समातिष्ठति शाश्वती। शाश्वती। अर्थात राजद्रोह न करणीयं। राजद्रोहेण भगवान एव दुष्टः स्यात्। यदि भगवान द्वेष्टि, यह ईश्वरं द्वेष्टि, हरिं द्वेष्टि, स लक्ष्मीमपि द्वेष्टि। यह लक्ष्मी द्वेष्टि तस्य निर्हानस्थिति और धर्मे धर्महानिर्भवति। सर्वलोकेभ्यः भ्रष्टः, सर्वदेव बहिष्कृतः, अप्रतिष्ठः, शाश्वती समाः, असंख्य वर्ष पर्यन्तम् अंधतामिश्रे निवसति। कः? राजद्रोही। अतो राजा अवश्यं मंतव्यः। ये सर्वं मूर्धाभिषिक्त राजा विषयकम् एतत्। अतो राजा ऐहिकामुष्मिकीं लक्ष्मीमतः प्रेप्सुरुदारधि राजानं बहुमन्येत सर्वलोकादिदैवतम्। ऐहिकीं लौकिकीं हय गज रथ वाजी पत्तिः गोभू हिरण्यादि लक्ष्मी धन धान्यादिकम्। ऐहिकीं आमुष्मिकीं ब्रह्मश्री ब्रह्मलक्ष्मी, योगलक्ष्मी, मोक्षलक्ष्मी। तो सर्वविधां लक्ष्मीं यः प्रेप्सुः प्राप्तुमिच्छति स राजानं बहुमन्येत सर्वलोकादिदैवतं। सर्वलोक संपूर्ण सर्वेषां लोकानां देवतं राजानं स बहुमन्येत सत्कुर्यात् इत्यर्थः। केवलयोर्ब्राह्मण नृपयोर्लक्ष्म्या अस्थिरत्वम्। ब्राह्मणे केवले लक्ष्मीर् न वसत्यदि मार्दवात्, अत्योग्र्याद् बिभ्यति क्षत्रे केवले नेच्छति स्थितिम्। ननु लक्ष्मी तु वैश्यानामेव तावद् भवति। सप्त किं विष्पुत्राः, सप्त विष्पुत्रः वैश्यपुत्रः, तेषु एव लक्ष्मी निवसति। ब्राह्मणेषु कथं न भवति? अतिमार्दवात्। ब्राह्मणाः अतीव मृदुलाः भवन्ति, अत एव तत्र लक्ष्मी न निवसति। अति औग्र्यात् क्षत्रियाः अतीव उग्राः भवन्ति, तथैव तानपि बिभ्यति। तो आपाततः लक्ष्मी को निवसति? वैश्यानां प्रसेवके निवसति। संसृष्ट्योस्तयो लक्ष्म्याः स्थैर्यम्। ब्रह्मक्षत्रे तु सम्पृक्ते यज्ञिशोममयात्मा च। वैश्यानाम् अत्र प्रसङ्गः नास्ति। यदि क्षत्राभ्यां यदि संपर्कः जायेत, कीदृशः संपर्कः? अग्निशोममयात्मनि। अग्नि और अग्नि सोमयोर्यथा संपर्क। ये अग्नि को आसीत्? अग्नि सोमयो ये दैत्यतन्त्रे उद्योते आसीत्। सोमे अग्नेर्यत् आह्लादकत्वं भवति, तत् चन्द्रमसः सम्पर्कात् निवसत्यति सम्प्रीत्या ग्रीष्मे शीत इव हरदे। तो तत्र यदि ब्राह्मण क्षत्रिय उभाभ्यां यत्र संपर्कः जायते, तत्र अति सम्प्रीत्या, अतीव प्रीता, मृदु मार्दवं न तु अति क्रौर्यम् औग्र्यम्। अतएव मध्यमे ग्रीष्मे शीत इव हृदे। यथा जलाशये, शीतल जलाशये यथा निवासः भवति, सुखावहः निवासः, प्रीतिपूर्वकः। तद्वत् ब्रह्मक्षत्रे इति उभयोः संपर्के सति एव लक्ष्मी निवसति। अपरः हेतुः द्वे हि ते विभृतो लोकस्थितिं सम्भूय तेजसी तयोर्हि सकला शक्तिः स्थिता विष्णोः क्रियात्मिका। द्वे हि ते विभृतो लोकस्थितिं। द्वे ब्राह्मणः क्षत्रिय, तयोः ऐकात्म्ये सति
अन्योन्य साहचर्ये सति लोकस्य स्थितिर्भवति। तयोर्हि सकला शक्तिः स्थिता विष्णोः क्रियात्मिकाया शक्तिः तत् उभयोः आश्रयेण निवसति। अन्वय व्यतिरेकाभ्यां तत्र दृष्टान्त कथनम्। अग्रे दृष्टान्तः दीयते, पठ्यताम्। महत्या यथा नद्याः कुसरो न धृतेः क्षमम् एवं लघुर्नरो नैव क्रियाशक्तेर्धृतौ क्षमः पारावारो यथा धीरो महतीं तां प्रतीच्छति ब्रह्मपुरुक्तं तथा क्षत्रं क्रियाशक्तिं प्रतीच्छति पूर्यमाणं महानद्या कुतटाकं विदीर्यते रक्षमाणस्तथाप्येको नैव पर्याप्यते तया। इदानीं नदी और कुसरः तटाक कुतटाक इत्यनयोः दृष्टान्तेन अस्य उपोद्बलकत्वेन दृष्टान्तः दीयते। दृष्टान्ते यथा महान् नदीः एकेन तटाकेन केनचित् तडाकेन विधृतुं न शक्यते। एवं लघुनरो नैव क्रियाशक्ति क्षमः। एवं लघुनरः लघुमानः अर्थात ऐश्वर्यादि विरहितः क्रियाशक्तिः धारणेः समर्थः न भवति। पारावारो यथा धीरो महतीं तां प्रतीच्छति ब्रह्मपृक्तं तथा क्षत्रं क्रियाशक्तिं प्रतीच्छति। यथा पारावारः तस्याः नद्याः यथा महतीं पारावारं प्रयच्छति नद्याः तथैव ब्रह्मपृक्तं क्षत्रं ब्राह्मणसम्पर्कात् क्षत्रियस्य तत्र क्षत्रियः तद्वत् क्रियाशक्तिं प्रतीच्छति प्रयच्छति। पूर्यमाणं महानद्या कुतटाकं विदीर्यते। यदि कदाचित् कुतटाके कुसरोवरे यदि नदी समाविष्टा स्यात् तत्तु भग्नमेव तावत् स्यात् तटाकं। रक्षमाणस्तथाप्येको नैव पर्याप्यते तथा। तत्र यद्यपि तस्य क्रियते तर्हि अपि नदी तस्मिन् समावेष्टुं न शक्यते। तो तटाकस्थानीयः ब्राह्मणः नदीस्थानीयः क्षत्रियः उभयोर्यदानीं सम्पर्कः भवति तदानीं किं भवति? पारावारो यथा धीरो महतीं तां प्रयच्छति ब्रह्मप्रकृतं तथा क्षत्रं क्रियाशक्तिं प्रतीच्छति। तडागः इदानीं संभृत्य तेन जलेन तस्य जलं तस्मिन् नद्यां समर्प्यते। उभयोः संगतिर्भवति। एवमेव यथा समुद्रगामिन्यां महत्यां सरिति ध्रुवम् उपस्नेहेन पूर्यन्ते सरांस्यन्यानि भूयसा प्रयुक्तायां क्रियाशक्तौ चक्रैवे चक्रवर्तिनः चक्रस्था हि प्रजा सर्वा समेधन्ते तथा श्रिया। समुद्रगामिनी महानद्याः यथा महत्यां सरिति ध्रुवं महत्यां महासरे यदा समुद्रे गच्छन्ति उपस्नेहेन पूर्यन्ते। उपस्नेह इत्यस्य अर्थः किं कृतं हिंदी अनुवादकेन? दिस वर्ड मास जान सकते बहुत से तालाब तथा अन्य जलाशय। उसी प्रकार चक्रवर्ती राजा द्वारा चक्र में प्रयुक्त क्रियाशक्ति के प्रयोग से चक्र में रहने वाली सारी प्रजाएं श्री सम से उत्पन्न हो जाती हैं। जिस प्रकार महासमुद्र नदी के जल से बहुत से तालाब उपस्नेहेन पूर्यन्ते। अन्य जलाशय भी उपस्नेह जलं भवति किम्? उपस्नेहेन संपर्केण न अन्य जलाशय पूर्ण हो जाते। चक्रस्था हि प्रजा सर्वा समेधन्ते तथा श्रिया। चक्रवर्त्यादीनां क्रियाशक्तौ अधिकार तारतम्यम्। सरांसि अन्यानि भूयसा पूर्यन्ते। चक्रवर्ती एतावता राजा सामान्येनैव व्याख्यातम्। तदनन्तरं चक्रवर्ती नृपः पूर्वां द्वितीयां मण्डलेश्वरः अधिकुर्यात् क्रियाशक्तिं तृतीयां विषयेश्वरः। महामात्रो द्विजातिर्वा यो बह्वी
रक्षति प्रजाः इमां नैको नरः कुर्यात् एकस्मै मानवाय तु। तो एकः चक्रवर्ती राजा भवति, द्वितीयः मण्डलेश्वरः भवति, माण्डलिकः, तत्र क्रियाशक्तिम् अधिकुर्यात्, तृतीयां विषयेश्वरः, विषयेश्वरः पौरजानपदादीनां यः अधिपः, महामात्रो द्विजातिर्वा, महामात्रो महा अमात्यः, महामात्यो द्विजातिर्वा यो बह्वी रक्षति प्रजा। द्विजाति महामात्यः प्रायशः ब्राह्मणा एव भवन्ति। ब्राह्मणस्य सम्पर्केण द्विजातिर्वा यो बह्वी रक्षति प्रजा इमां नैको नरः कुर्यात् एकस्मै मानवाय। तत्र एकैकस्य मानवस्य अन्यस्य कृते यत् उपकारित्वम् अत्र नाभिप्रेतं, किन्तु सर्वेषां बह्वी रक्षति प्रजा, सर्वेषामेव प्रजानां रक्षणार्थं महामात्रो इति अस्य महामात्यः इति पदं समीचीनं प्रतीयते। महामात्यः द्विजातिर्वा यो बह्वी रक्षति प्रजा इमां नैको नरः कुर्यात् एकस्मै मानवाय तु। इमामेको नरः कुर्यात् एकस्मै मानवाय तु। इमां नैको नरः कुर्यात् इति अस्य पदसंगतिः समीचीनं भवति। अधिकारः क्रियायाश्च शक्तेस्ते प्रदर्शितः रूपमस्य यथा वन्मे गदतस्तन्निशामय। अत्र मंत्र इति पदेन मंत्रशक्तिः यत् मंत्रशक्तिः अत्र द्वादश राज किं भवति, द्वादश राजमण्डलं भवति। अरि सुहृद अरि मित्र उदासीन इति तिसॄणां मित्रस्य अरि मित्रस्य उदासीनः मित्रस्य अरिः अरेर्मित्रः अरेरुदासीनम् अरेररिः इत्यादि द्वादश राजमण्डल एव अत्र मन्त्रम् इति पदेन निर्दिष्टम्। अधिकारः क्रियायाश्च शक्तेस्ते सम्प्रदर्शिता रूपमस्य यथा वन्मे गदतस्तन्निशामय। तो क्रियाशक्तेः अधिकारः नाम कस्मिन् कः अधिकृतः ये एतावता सम्प्रदर्शिता। तो ब्राह्मणानां क्षत्रियाणां सम्पर्कात् एव महामात्यः राज्ञां चक्रवर्ती नृपस्य महा अमात्य इत्यादीनां संसर्गेण प्रजानां सर्वेषामेव प्रजानां रक्षणं भवति। इमानैको नरः कुर्यात्। एकः नरः एवं एकेनैव मनुष्येन एवं भवितुं न शक्नोति सर्वेषाम्। अतएव अत्र चक्रवर्ती, मंडलेश्वरः, विषयेश्वरः, महामात्यः इत्यादि क्रमेण एतेषां सम्पर्केणैव क्रियाशक्तेः किं भवति, क्रियाशक्तेः अधिकारतारतम्यम् एवं भवति चक्रवर्ती इत्यादि तारतम्येन। रूपमस्य अधिकारः क्रियायाश्च शक्तेस्ते सम्प्रदर्शिता रूपमस्य यथा वन्मे गदतस्तन्निशामय। इदानीं क्रियाशक्तिः यस्य क्रियाशक्तिः सौदर्शिनी शक्तिः तस्य यथावत् रूपं व्याख्यायते। तत् श्वः प्रवर्तयिष्यामः। ओम नारायण परो व्यक्तादण्डमव्यक्त संभवम् अंडस्यान्तस्तु मे लोका सप्तद्वीपा च मेदिनी। नारायण। श्वः अहं कञ्चित् ऋग्वेदविषये चर्चायां श्वः कश्चित् चर्चा भवति। श्वः अस्माभिः अपि अत्र पूजनं करणीयम् अष्टम्याम्। अतः श्वः अनध्यायः स्यात्। दिवाकर जी चलिए चले।